योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं नमो भगवते पुरुषाय तुभ्यं। श्री गुरुभ्यो नमः। वंदे संस्कृत मातरम्। शुभ सायं सर्वेषां। अद्य यद्यपि एतत् पद्यं तद्दिने एव उक्तवती तथापि किञ्चित् मनसि अन्य विषयाः अपि आगताः अतः एतदपि वक्तुम् इच्छामि अत्र। दृश्यते वा? अस्तु, तद् बृहत् करोमि इति अत्र कृतवती। अत्र तु प्रथमपादत्रये मालविकायाः अङ्गाङ्गवर्णनम् अस्ति। प्रायः संस्कृत साहित्यम् इत्युक्ते कालिदासः, कालिदासः इत्युक्ते केवलं शृङ्गारकविः इति सर्वे प्रायः ये किञ्चित् संस्कृतं पठितवन्तः कालिदासस्य विषये एषा एव, ओ कालिदासः शृङ्गारक, भवतां कालिदासः शृङ्गारकविः इत्येव श्रूयते। किन्तु अस्तु, शृङ्गाररसः तु अस्त्येव, रसराजः राजः सः, अतः तद्विना लोके किमपि न प्रचलति। अनन्तरं यत्र शृङ्गारः तत्र प्रीतिः, यत्र प्रीतिः तत्र लोकदर्शनमेव भवति, तद् आराधनाभावः अपि अस्ति। सः शृङ्गारमाध्यमेन अध्यात्मपर्यन्तं गन्तुं रससिद्धः कविः कालिदासः। अत्र प्रथमपादत्रये मालविकायाः अङ्गाङ्गवर्णनम् अस्ति, किन्तु चतुर्थपादे छन्दो नर्तयितुर्यथैव मनसः श्लिष्टं तथा स्या वपुः। तत्र पश्यन्तु कालिदासस्य तदेव अन्य पादत्रयमपि तस्य आशयं स्पष्टीकरोति। नर्तयितुः छन्दः इत्युक्ते यः इदानीम् अत्र नाट्याचार्यः, तस्य अभिप्राये इदानीं यः नाट्यं शिक्षयति तस्य मनसि तस्य सः सच्चिष्यां प्राप्तुं तपः करोति। तस्य तपसः साकारमूर्तिः इव मालविका अस्ति। एतद् कला कापि भवतु, तत्र एषा एतत् तादात्म्यम् आवश्यकमेव। तत्र इदानीं गायन कोऽपि गायति इति चिन्तयतु, तदा शिक्षकः कीदृशीं शिष्याम् इच्छति? स्वरः केवलं माधुर्यं न, तत्र मार्गः देशी तद् अभिव्यक्ति कर्तुं तत्र नैपुण्यता भवेत्। शिक्षकः यथा पाठयति तम् अतिशयेन गातुं प्रयत्नः करणीयः। सर्वं भवति, चित्रकलामेव स्वीकरोतु अथवा केवलं कवित्वमेव स्वीकरोतु, सर्वत्र तस्य सम्पूर्णता परिपूर्णता आवश्यकी एव। अतः अत्र मालविकायाः प्रशंसायां नर्तयितुः अभिप्रायः, तस्य मनसि एवं नर्तनं कर्तुम् एत शरीरम् एवं स्यात् इति या कल्पना आसीत् तथैव अस्ति इति, अतः तादृशम् अत्र यद्यपि तत् वर्णनम् अस्ति, सारे टैलर् मेड् इति तत् यथावत् अस्ति, तस्य मनसि एवमेव भवेत् नर्तयितुं शरीरम् एवं भवेत् इति या कल्पना अथवा तपसः साकारमूर्तिः इव मालविका अस्ति अत्र। अनन्तरम् अग्रिमश्लोके
पुनः अत्रापि तथैव अहं चलितम् इति विषये उक्तवती। तत्र प्रथमं एषा गायति अनन्तरं नर्तनं करोति। तत्र पदानि तावन्ति अति निबिडानि न सन्ति। दुर्लभः प्रियस्तस्मिन् भव हृदय निराशम् अम्बहे अपाङ्गकोमे प्रस्फुरति किमपि वा महा एषो सौचिरदृष्टः कथम् उपनेतव्यः नाथ मां पराधीनां त्वयि गणय सतृष्णां। तत् चलित विषये तद्दिने उक्तवती। परिव्राजिका तु दुष्प्रयोज्यं चलितमेव तद् एकाश्रय संशयः तदेव करोतु इति सूचितवती। तत्र कः प्रथमपादे दुर्लभः प्रियः दुर्लभः तस्मिन् हे हृदय भव निराशम् इति तत्र तस्य स्वद् तत्र भावना किम् अस्ति निर्वेदः इत्युक्ते दुःखम् अस्ति। द्वितीयपादे हे अम्ब मे अपाङ्गः अपाङ्गकः वामः अपाङ्गकः किमपि प्रस्फुरति तत्र किम् अस्ति किञ्चित् आशाभावना अस्ति। भावाः भिन्नाः सन्ति प्रत्येकस्मिन् पादे। अनन्तरं एषोऽसौ चिरदृष्टः कथम् उपनेतव्यः कथम् एतस्य दर्शनं कथं वा प्राप्नोमि इत्यत्र सङ्कल्पः मनसः का सिद्धता किं वा करोमि इति तादृशी चिन्ता अस्ति। चतुर्थे आत्मार्पणं नाथ पराधीनां सतृश त्वयि सतृष्णां गणय। एवं भिन्न भिन्न भावनाः एकस्य अनन्तरं एकम् आगच्छति। अत्र नाथ माम् इति पश्यन्तु। प्रायः ये नर्तनं नर्तनकार्यक्रमान् दृष्टवन्तः अथवा सङ्गीतं ये श्रुतवन्तः एकमेव पङ्क्ति अथवा एकमेव पदं स्वीकृत्य विधविधे वैविध्यं तत्र इव दर्शयन्ति। सङ्गीते सङ्गति इति वदामः तस्य। अत्र सञ्चारीभावाः इत्युक्ते भिन्नभिन्न तत्र निर्वेदः आगच्छति। अनन्तरं एतत् नवरसानां त्रयस्त्रिंशत् सञ्चारीभावाः सन्ति। तद् रसानुगुणं भिन्नभिन्न एकैकस्य पादस्य या भावना अस्ति तदनुगुणं सा प्रत्यङ्गे अनन्तरं मुखे सर्वत्र परिपूर्णतया सा करोति। नाथमां पराधीनाम् इत्येव सा तस्य स्वस्याः पराधीनतायाः कारणं विधविधेन तस्य शर्मिष्ठायाः यद्यपि सा कुर्वती अस्ति कथं सा पराधीना तत्र कारणं किम् अनेकानि कारणानि भवति। अतः अत्र विप्रलम्ब शृङ्गाररसः तस्य एकैकपादमपि स्वीकृत्य अनन्तरं तत्रापि प्रमुखतया नाथ मां पराधीनम् इति विभिन्नशैल्या तत् प्रदर्शयति। तद्दिने वक्तुं विस्मृतवती न यतः अत्र तु एतत् श्रव्यकाव्यं श्रव्यकाव्यम् इत्युक्ते यद्यपि एतत् नाटकं वयम् इदानीं श्रव्यत्वेन आस्वादयामः। पूर्वम् आकाशवाणी इदानीमपि अस्ति तत् पुनः तस्य प्रसारः भवति। चलच्चित्राणां सौण्ड् ट्राक् इति वयं बाल्ये एतत् बहु श्रुतवन्तः बहु इष्टवन्तः अपि। तत्र किं श्रोतॄणाम् एव कल्पना एवं भवति तत्र। अतः कदाचित् पुस्तकानां यदा चलच्चित्रं क्रियते वयं पुस्तकं दृष्ट्वा एवं मनसि एव एकां कल्पनां कुर्मः। चित्रे तत् पश्यामः चेत् ओ तत्रैव तदा एव मया इतोपि अधिकम् अनुभूतम् इति चिन्तयामः तथा भवति। अतः अत्रापि कालिदासः मालविकायाः नृत्यद्वारा नाट्यशास्त्रस्य समग्रं प्रमुख अंशान् अत्र समग्रान् अंशान् अत्र आनीतवान् अस्ति। अस्तु अत्र अग्रे पश्यामः। भो चतुष्पदं वस्तुकं द्वारं कृत्वा त्वयि उपक्षिप्त इव आत्मा तत्र भवत्या। विदूषकः वदति अत्र केचन अथवा केषाञ्चन जनान्तिकम् अपवार्य इत्यस्मिन् विषये यदि संशयः अस्ति नाटके किं भवति इति इदानीं
प्रश्नः भवति किं राजा रंगमञ्चे जनानां समीपं गत्वा मालविकायाः अंगांगवर्णनं करोति वा इति तत् तथा न एकम् उदाहरणं वदामि चलचित्रे किं भवति उत्तमः एकः पुरुषः अस्ति इति चिन्तयामः सः किमपि कुकार्यं कर्तुं प्रेरण कापि समस्या किमपि भवति अतः तस्य मनः एव इदानीं एकत्र आत्मानं स्थापयति अन्यत्र तस्य प्रतिबिम्बः वा अथवा अन्य अत्र कृष्णवर्ण वस्त्रं धरति चेत् तत्र श्वेतवर्णं तस्य मनः एव विभिन्नः भूत्वा एवं न करोतु इति वदति एतत् सर्वं सर्वत्र एतत् साधु एव अत्रापि जनानां समीपे आगत्य वदति इत्युक्ते साक्षात् ताम् उद्दिश्य न वदति तस्य मनसि किम् अस्ति इति जनाः अवगच्छन्ति धारावाहिनीषु अपि एकः किमपि मनसि किमपि कुकृत्य विषये तद्विषये बहु उपायं करोति वयं सर्वे जानीमः गृहजनाः गृहजनेषु कोऽपि तद् न जानाति वयं चिन्तयामः एतत् कथं वयं जानीमः सः किं करोति इति अग्रे इति तत् सः एव क्रमः अत्र राजा रजनान्तिकम् इत्युक्ते तत्र आगत्य स्वमनसि किम् अस्ति इति वदति केवलं तस्य मनसि यदस्ति वयं जानीमः तत् मालविकाम् उद्दिश्य अथवा महाराज्ञीम् उद्दिश्य वक्तुं न पारयति अतः तथा अस्ति विदूषकः अपि अत्र जनान्तिकं भो चतुष्पदं वस्तुकं द्वारं कृत्वा त्वयिक्षिप्तैव आत्मा तत्र भवत्या सा यथा अभिनयं कृतवती चतुष्पदं वस्तुकं द्वारीकृत्य तद् निमित्तं कृत्वा त्वयि आत्मा उपक्षिप्ता तत्र भवत्या आत्मा उपक्षिप्तैव त्वयि एव तस्याः मनः लीनः अस्ति इव भाति इति विदूषकः वदति राजा सखे एवम् आवयोः हृदयं सत्यम् एतदेव आवयोः हृदयम् इत्युक्ते समानमस्ति अनया खलु जनमिमम् अनुरक्तं विद्धि नाथेति गेये वचनमभिनयन्त्या स्वाङ्गनिर्देशपूर्वं प्रणयगतिमदृष्ट्वा धारिणी सन्निकर्षात् अहमिव सुकुमारप्रार्थना व्याजमुक्तः तत्पूर्वतनं विषमछन्दः तत्र प्रत्येकस्मिन् पादे अक्षराणि भिन्नानि अतः विषमछन्दसां बहूनि नामानि सन्ति तत् तथा वक्तुं न शक्यते अत्र तु मालिनि पञ्चदश अक्षराणि सन्ति जनमिमम् अनुरक्तं विद्धि नाथ इति गेये वचनम् अभिनयन्त्या स्वाङ्गनिर्देशपूर्वं प्रणयगतिम् अदृष्ट्वा धारिणीसन्निकर्षात् अहम् इव सुकुमारप्रार्थनाव्याजमुक्तः तत्र अन्वयं वदामि नाथ इमं जनम् अनुरक्तम् विद्धि नाथ इमं जनम् अनुरक्तं विद्धि इति गेये वचनं स्वाङ्गनिर्देशपूर्वं अभिनयन्त्या धारिणी सन्निकर्षात् प्रणयगतिम् अदृष्ट्वा सुकुमारप्रार्थना व्याजमुक्तः इव इत्युक्ते तद् आत्मानम् उद्दिश्य वदति अहं सुकुमारप्रार्थना व्याजमुक्तः इव इति वदति किम् इति पश्यामः सा उक्तवती पूर्वस्मिन् श्लोके नाथ मां पराधीनम् इति बहुविधेन सा तत् अभिनयं कृतवती गायनेपि तद् विविधभावनां तत्र आनीतवती इमं जनम् इति एवं निर्दिश्य वदति आत्मानं निर्दिश्य यद्यपि सा शर्मिष्ठायाः गीतमेव गायति तत्र आत्मनः दशाम् अपि यथा वर्णयति तथा आसीत्
अतः इमं जनम इत्युक्ते माम मालविकाम इति तदतः सः अर्थः त्वयि अनुरक्तम त्वयि इत्युक्ते महाराज तस्मिन् अग्निमित्रे अनुरक्तम अनुरक्तम इत्युक्ते मन मनः तत्रैव लग्नम अथवा स्निग्धम अनुरक्तम इति विद्धि विद्धि इत्युक्ते जानीहि कमनाथ हे स्वामिन् इमं जनम इत्युक्ते माम इति तत्र इमं जनम इति आत्मानं निर्दिश्य वदति खलु अतः इमं जनम अनुरक्तम विद्धि इति गेये इति सा किं करोति गेये इति गीते सा एवं वदति स्वांग निर्देश पूर्वं वचनं अभिनयन्त्या आत्म शरीर निर्देश पूर्वं आत्मानं निर्दिश्य एवं सा वदन्त्या एव हस्तादिभिः नेत्र नेत्राभ्यां एवं अभिनयः भिन्न विभिन्न प्रकारेण भवति अतः एवं प्रकाशयन्ति मालविकया धारिणी सन्निकर्षात् धारिणी सन्निकर्ष इत्युक्ते सामीप्या धारिणी महाराजस्य पार्श्वे एव अस्ति धारिणी सन्निकर्ष धारिणी देव्याः सामीप्यात् सामीप्यम् इति हेतोः इति कारणात् प्रणयगतिम् अदृष्ट्वा प्रणयगतिम् अग्रे कथं गन्तव्यम् इति सा न जानाति अदृष्ट्वा इत्युक्ते दर्शनमपि भवति ज्ञानमपि भवति न ज्ञात्वा सुकुमार प्रार्थन अहम् सुकुमार प्रार्थना व्याजमुक्तः इव मामेव उद्दिश्य अतीव सुकुमारतया प्रार्थितवती अहम् पराधीना कथं वा भवत् किम् उक्तवती तत्र प्रणयगत सुकुमार न पूर्व पूर्वस्मिन् श्लोके नाथ मां पराधीनां त्वयि गणय सतृष्णाम् इति उक्तवती खलु अतः कथं तद् शक्यम् इति सुकुमार प्रार्थना अतीव मृदु मृदुला प्रार्थना कृता व्याजमुक्तः अहम् इत्युक्ते मामेव सा प्रार्थना द्वारा अहम् उक्तः व्याज इत्युक्ते तन्निमित्तीकृत्य अहम् उक्तः इति वदति अस्तु मालविकायाः नर्तनं समाप्तम् गीतान्ते गन्तुमिच्छति तस्याः केवलं नर्तनं तत्रापि आचार्यः उक्तवान् आसीत् मुक्तसाध्वसा असत्वस्था भव एवं सर्वम् अतः सा अत्यन्ततादात्म्येन तत्रैव लीना भूत्वा नर्तनं गायनं सर्वं प्रस्तुतवती इदानीं गी नर्तनं समाप्तम् अतः अन्तः गन्तुम् इच्छति तस्याः कार्यं समाप्तम् विदूषकः चिन्तयति इतोपि किञ्चित् कालं सा तु नर्तनं कृतवती इदानीं गच्छति इदानीं गच्छति चेत् गच्छति एव अतः किमपि उपायं कृत्वा इतोपि किञ्चित् कालं मालविकां तत्रैव सभायां यथा तिष्ठति तथा करणीयम् इति विदूषकः किं करोति भवति तिष्ठस्व तिष्ठ इति तिष्ठस्व मध्यमपुरुषे अस्ति सा तरुणी इतोपि विदूषकः ज्येष्ठः तत्रापि महाराजस्य आप्तसचिवः सः अतः अधिकारवाण्या वदति भवति तिष्ठस्व किमपि विस्मृतं क्रमभेदेन तावत् भवत्या नाट्यकरणसमये भवति किमपि विस्मृतवती क्रमभेदः इत्युक्ते इन् द आर्डर् इन् द आर्डर् इत्युक्ते something you missed out you missed the proper order evam vadati ganadasah saha tasya kim etat sampurnataya sarvaihi yadya saha vidushakava vidushakahava bhavatu athava parivrajika bhavatu athava rajava bhavatu sarvaihi anumodanam prapya eva गन्तव्यम् इति तदा एव समाप्यते इति तस्य मनसि अतः वदति वत्से स्थीयताम्
उपदेश विशुद्धौ यास्यसि विशुद्धौ इत्युक्ते तत्र निर्दोषं मम शिक्षणे अथवा यथा भवति शिक्षितवती तत्र किमपि दोषं कोऽपि न दर्शये अतः उपदेश विशुद्धौ यास्यसि तत् श्रुत्वा एव तस्य निर्दोषत्वं श्रुत्वा एव गन्तुं शक्नोषि शक्नोसि पुनः सा निवृत्य स्थिता सा इदानीं गन्तुं सिद्धा आसीत् पुनः तत्रैव तिष्ठति इदानीं तस्याः पुनः आत्मगतं सः चिन्तयति अहो सर्वास्वस्थासु चारुता शोभां पुष्यति इदानीं पूर्वं तु सा गीतं गीतवती नर्तनं कृतवती यदा सा आगतवती सभां महाराजस्य संपूर्ण तस्य अवधानं तस्याः नर्तन गायन आस्वादने एव आसीत् इदानीं एव सः पुनः ताम् पश्यन् अस्ति अहो सर्वासु अवस्थासु इदानीं स्थितवती सा नर्तनं न करोति गायनमपि न करोति अतः एवं तस्य अत्यंत प्रशंसा कुर्वन् एवं वदति सर्वासु अवस्थासु तिष्ठति वा एवं परिवृत्य गच्छति वा यत्किमपि करोतु चारुता शोभां पुष्यति सर्वत्र सौंदर्यमेव अस्ति सौंदर्यस्य खनिः एषा मालविका इति तथा हि वामं संधिस्तिमितवलयं न्यस्य हस्तं नितंबे कृत्वा श्यामा विटपसदृशं स्रस्तमुक्तं द्वितीयं पादांगुष्टा ललितकुसुमे कुट्टिमे पातिताक्षं नृत्तादस्य स्थितमतितरां कांतं ऋज्वायतार्धं पुनरेकवारं पठामि वामं संधिस्तिमितवलयं न्यस्य हस्तं नितंबे कृत्वा श्यामा विटपसदृशं स्रस्तमुक्तं द्वितीयं पादांगुष्ठालुलितकुसुमे कुट्टिमे पातिताक्षं नृत्तादस्य स्थितमतितरां कांतं ऋज्वायतार्धं वामं संधिः संधिस्तिमितवलयम् एकमेव तथा स्वीकुर्मः संधिस्तिमितवलयम् न्यस्य हस्तं नितंबे कृत्वा श्यामा विटपसदृशं स्रस्तमुक्तं द्वितीयं पादांगुष्ठा तत्र समासः यत्र अस्ति तत्र पदच्छेदः न उचितं भवति पातिताक्षं तत्रापि तथैव नृत्ताद् अस्याः केवलं तत्र स्थितं अतितरां कांतं ऋज्वायतार्धं केवलं तत्र ऋ स्वरस्य ऋज्वायतार्धम् अस्तु अन्वयं पश्यामः संधिस्तिमितवलयं वामं हस्तं नितंबे न्यस्य द्वितीयं श्यामाविटपसदृशं स्रस्तमुक्तं कृत्वा पादांगुष्ठालुलितकुसुमे कुट्टिमे पातिताक्षं ऋज्वायतार्धं अस्याः स्थितं नृत्तात् अतितरां कांतं यदि आवश्यकं पुनरेकवारं वदामि ये एतस्य प्रतिकृतिं स्वीकृतवन्तः पुनः यदि पठितुम् इच्छन्ति तद् कथं एतस्य अर्थः अर्थावगमनं अन्वयक्रमेण योजयामः चेत् सुलभं भवति इति धिया तद् वदामि संधिस्तिमितवलयं वामं हस्तं नितंबे न्यस्य एवं क्रमेण योजयामः चेत् तदा सुलभं भवति अर्थावगमनम् अतः एतत् करणीयं तत्रापि कालिदासस्य पद्यानां विषये तु आवश्यकमेव यतः पदानि तादृशानि भवन्ति द्वितीयपादे
द्वितीयं श्यामा विटप सदृशं स्रस्तमुक्तं कृत्वा तृतीय पादे पादांगुष्ठा लुलित कुसुमे कुट्टिमे पातिताक्षं रुज्वायतार्धं अस्याः स्थितं नृत्तात् अतितरां कांतम् इदानीं मालविका तिष्ठति तत्र सा कथम् अस्ति इति तस्याः पुनः तस्याः वर्णनम् एव इदानीं तत्र एतत् पद्यं पुनः पुनः वदामः चेत् अस्माकं नयनयोः एवं निमील्य तदेका कल्पनां कुर्वन्तु एका अत्यन्तसुन्दरी अस्ति सा कथं स्थितवती इति अस्ति वामहस्तः कुत्र अस्ति दक्षिणहस्तः कुत्र अस्ति पादौ किं कुरुतः एवमेव अस्ति अत्र तस्य पश्यामः किं तत्र सन्धिस्तिमितवलयं वामं हस्तं नितम्बे न्यस्य वामहस्तः सव्यहस्तः वामहस्तः लेफ्ट हैंड तत्र सन्धिः इत्युक्ते एषः मणिबन्धः एषः अस्ति खलु एवम् अस्ति हस्तः एवं नितम्बे अस्ति तत्र किम् अस्ति वलय सा वलयं सर्वं वलयानि धृतवती कङ्कणानि The, it's round, this part is round, and all the bangles, they have come here. Stimitavalayam, they cannot come further. And it also, that adds beauty. All the bangles, they have come together at this place. Sandhyastimitavalayam, tadrasham, vamam hastam, nitambenyasya, atra, evam, kati bhage, tatra. नितंब प्रदेशे न्यस्य स्थापयित्वा अनन्तरं द्वितीयं हस्तं कथमस्ति तत् शिथिलम् अस्ति इट इज लेट लूज तत् कथमस्ति श्यामा विटप सदृशं स्रस्तमुक्तम् इट मीन्स इट इज लेट लूज इट इज जस्ट बाय द साइड एंड कथमस्ति श्यामा विटप सदृशं श्यामा इत्युक्ते प्रियंगो कालिदासस्य पुनः काले अभिज्ञानशाकुन्तले अपि अस्य प्रियङ्गुवृक्षस्य पिटप इत्युक्ते शाखा तद् अतीव मनोहरम् अस्ति इति सः तस्य वृक्षस्य शाखाः यूजलि द स्मूत् आर्म्स् आर् कम्पेर् टु दट् सो श्यामा विटप सदृशं स्रस्तमुक्तं कृत्वा इट्स् वेरि फ्री इट्स् नाट् इन् एनी स्टिफ् पोजिशन् स्रस्तमुक्तं कृत्वा एंड पादांगुष्ठालुलित कुसुमे कुट्टिमे पातिताक्षं संवेर पश्यतु सा तु प्रथमवारं अत्र सभां प्रविष्टवती सभां इत्युक्ते अत्र राजसभा महाराजः अस्ति देवी धारिणी अस्ति परिव्राजिका अस्ति सव्य सभायां पूर्वमपि सा नर्तनं कृतवती किन्तु स्पर्धा मनसि विभिन्न भावनाः भयमपि अस्ति संकोचः लज्जा सर्वम् अस्ति अतः सा किं करोति साक्षात् कमपि द्रष्टुं सा न शक्नोति महाराजं पश्यति वा न पार्श्वे धारिणी अस्ति धारिणीं पश्यति वा तदपि न शक्यते परिव्राजिकां पश्यति वा अथवा विदूषकं पश्यति वा तद् बहु अनुचितं भवति अतः किं करोति पादाङ्गुष्ठालुलितकुसुमे नर्तनसमये प्रायः कुसुमानि विकीर्णानि सम् फ्लवर्स् दे हेड् फालन् देर् एकं वा पुष्पद्वयं वा पादाङ्गुष्ठलुलित इत्युक्ते यूजुलि आमृष्ट शी इस् जस्ट् जेण्ट्लि पुशिङ्ग् देम् असैड् and where are her eyes kuttime patitaksham somewhere kuttima is the pavement usually yatra spatika mani nirmita sopanani bhavanti somewhere far beyond her eyes are there tadrasham asti
एवं अनन्तरं ऋज्वायतार्धम् दिस पार्ट इज स्ट्रेट एंड द लोअर पार्ट इज अ बिट कर्व्ड यू हैव टू इमेजिन दिस एक्चुअली ऋज् आयतार्धम् आयत अर्धम् अर्धभागः उपरितन भागः किञ्चित् ऋजु ऋजु इत्युक्ते इट्स स्ट्रेट अधोभागः किञ्चित् वक्रम् अस्ति वक्र इज वे ब्यूटिफुली कर्व्ड एवं स्थितम् अस्ति एवं नर्तनात् अतितरां कांतम् दिस पोज ऑफ मालविका इट इट्स मोर ब्यूटिफुल देन व्हाइल शी वाज डांसिंग एकवारं आंग्लभाषायां एतत् पठामि किन्तु यदा संस्कृतपदानां अर्थः भवति तदा तस्य स्वारस्यमेव भिन्नं तस्य आंग्लानुवादं केवलं पठामि तादृश कष्टमपि नास्ति वेर इज हर राइट हैंड लेफ्ट हैंड व्हाट इज शी डूइंग अत्र लज्जा विषये अन्यदेकं कुमारसंभवे एकत्र पार्वत्याः विवाह प्रसंगः अस्ति नारद मुनिः आगच्छति एवं ईश्वरः एव पार्वत्याः पतिः भवितुं भवति भविष्यति इति सः वदति माता अपि अस्ति पार्वत्याः माता पिता अस्ति सा तां वार्तां श्रुत्वा अतीव लज्जया तस्याः हस्ते कमलपुष्पम् अस्ति लीला कमलपत्राणि गणयामास पार्वती इति एकं श्लोकस्य एकं वाक्यं भवति तत् कमलपत्राणि लीला कमलपत्राणि तस्याः हस्ते इदानीं क्रीडनकं जातं तद् एवमेव गणयामास कति दलानि सन्ति कदा मम विवाहः बहु अर्थाः एकस्य अनन्तरम् एकं तदेव ध्वनिः इति तत्र जस्ट् एज़ अ बेल रिंग्स एंड इट प्रोड्यूसेस् दट एकोइंग एफेक्ट दट रिंगिंग अनुरणनं भवति तदा पदानां व्यञ्जकशक्तिः भवति कालिदासस्य काव्येषु नाटकेषु तद् अतीव तदेव आस्वादनीयम् आंग्लानुवादः एतत् संगणके इन गूगल इफ यू सी द ट्रांसलेशन दट यू विल गेट इन प्लेंटी बट ईच वर्ड एंड यू हैव टू इमेजिन हाउ शी इज स्टैंडिंग एंड देन अडमायर कालिदास हाउ ही कैन ब्रिंग आउट सच अ ब्यूटिफुल पास्चर ऑफ मालविका इन वर्ड्स देन यू विल अडमायर just oh this is looking at Malavika's each this thing body how he has described oh Kalidasa means it is only this is a very wrong impression if we are giving this how in small in very little words how Kalidasa brings in the beauty and whether it is about the dancer or whether it is about the teacher his qualities everything we have to admire that So if you want, I'll read, but I don't, only for your this thing, okay? Atitaram kantamiti tataha arabhyate, far lovelier than her dancing is her standing attitude. That is the summary of this. Far lovelier, atitaram kantam, than her dancing is her standing attitude, in which the upper half of her body is straight drawn up. ऋजु आयतार्धम द अपर हाफ ऑफ हर बॉडी स्ट्रेट ड्रान अप एंड इन विच शी हैविंग प्लेस्ड ऑन हर हिप हर लेफ्ट हैंड विथ इट्स ब्रेसलेट्स स्टिकिंग मोशनलेस टू द जॉइंट ऑफ हर रिस्ट इट बिकम्स टू व्हाट्स दैट यू somehow I don't enjoy if you can understand that much it's see when you imagine that picture all the bangles have come to the wrist part that is different so with the bracelet sticking motionless to the joint of her wrist made the other hang down loosely like the branch of the shama or the priyangu creeper or it's a shrub also usually creeper means it will be very slender atra tu tatha nasti it is full of life it's very smooth so he is casting her eyes on the pavement kuttime pati taksham somewhere tad rajaprasadaha it's not an ordinary house
So naturally everywhere, like usually Kuttima is the pavement with mosaic and some art, these tiles that are laid with that. That is Kuttima usually. So her eyes on the pavement. The flowers on which are being gently pushed aside by her with her toe. And this is the picture of Malavika, who is standing at the order or instruction of Vidushaka and also by her Natyacharya. Prayaha etat jnatam iti manye. Devi Dharani chinta ki prichati. किम येषः सामान्य विदूषकः यदि राजा किमपि वदति चेत् तत्र उचितं ननु गौतम वचनमपि आर्यो हृदये करोति आर्य इत्युक्ते अत्र गणदासः शिष्यम् उक्तवान् तिष्ठ इति तिष्ठस्व इति उक्तवान् खलु अतः ननु गौतम वचनम् अपि आर्यो हृदये करोति सामान्यः येषः ब्राह्मणः विदूषकः तस्य वचनमपि हृदये करोति इत्युक्ते तद् सः तस्यापि तादृशं महत्त्वं ददाति वा भवान् इति पृच्छति तदा गणदासः वदति देवी मैवं मा एवं तथा न चिन्तयतु देवप्रत्ययात् संभाव्यते सूक्ष्मदर्शिता गौतमस्य इति देव प्रत्यय देव इत्युक्ते देव इति नाटके महाराजस्य महाराजं महाराजस्य विषये यदा वदति तत्रत्र भवान् देवः इति एतत् सर्वं भवति देव प्रत्ययात् देवस्य प्रत्ययः इत्युक्ते संबंधः इति देव प्रत्ययात् महाराजस्य संसर्गेण सहवासेन गौतमस्य सूक्ष्मदर्शिता संभाव्यते संभाव्यते एवं ऊहितुं शक्यते सूक्ष्मदर्शिता दट अक्यूटनेस और शार्पनेस तस्य नाट्य विषये अथवा एवं उक्तवान् खलु किमपि क्रमभेदः इति अतः सहता सह तस्यापि ज्ञानम् अस्ति इति ज्ञायते कथम् इत्युक्ते सर्वदा महाराजेन सह वर्तते सह अतः तस्मिन् अपि सूक्ष्मदर्शिता वर्तते इति पश्य इति वदति एतत् एकं सुभाषितवत् पठामः मन्दोप्यमन्दतामेति संसर्गेण विपश्चितः पंकच्छिदः फलस्येव निकषेणाविलं पयः सत्संगस्य प्रयोजन विषये अपि एतत् सुयुज्यते मन्दोपि मन्दोपि अमन्दताम् इति मन्दोप्यमन्दताम् इति संसर्गेण विपश्चितः पंकच्छिदः फलस्येव निकषेणाविलं पयः मन्दः अपि अमन्दताम् इति संसर्गेण विपश्चितः पंकच्छिदः फलस्य इव निकषेण आविलं पयः अन्वयं पश्यामः विपश्चितः संसर्गेण मन्दः अपि अमन्दताम् एति एवं योजयामः चेत् अत्यन्त सुलभं भवति विपश्चितः संसर्गेण मन्दः अपि अमन्दताम् एति पश्यन्तु कियत् सुलभं भवति विपश्चित् विपश्चितः तत्र षष्ठी अस्ति विपश्चित् इत्युक्ते तद् यः प्रकृष्टं चिन्तयति इति विपश्चित् सः भवति पण्डितः इति विपश्चितः संसर्गेण संसर्गः इत्युक्ते किं सङ्गः सहवासेन विपश्चितः सहवासेन एव मन्दः मूढमतिः अल्पमतिः अपि अमन्दताम् एति तस्य अमन्दताम् एति इत्युक्ते तस्य जडताम् अथवा अज्ञानं मन्दता इत्युक्ते अज्ञानं जडता अमन्दताम् एति इत्युक्ते बुद्धिवैषद्यं तस्य बुद्धिः विकसति
सामान्य जनस्यापि महाजनस्य संसर्गेण सहवासेन बुद्धिः विकसति गुणवज्जन संसर्गात् याति स्वल्पोपि गौरवम् तत्र पुनः एक निदर्शनम् आसीत् पुष्पमालानुषंगेण सूत्रं शिरसि धार्यते इदानीं पुष्पं पुष्पमालायां सूत्रं भवति मध्ये तद् सूत्रेण एव एतानि पुष्पाणि ग्रथितानि भवन्ति यथा सामान्य सूत्रमपि पुष्पैः सह देवाय समर्पिताः भवन्ति ततः सामान्यस्यापि सत्पुरुषाणां सहवासेन भवति इति तत्रापि तथैव अस्ति एवम् अत्र वदति विपश्चितः संसर्गेण मन्दः अपि अमन्दताम् एति अमन्द एति इत्युक्ते प्राप्नोति अथवा भजते अमन्दता इत्युक्ते बुद्धिवैषद्यं बुद्धिविकासं मूढः मन्दः जडमतिः अल्पमतिः सः अपि तस्यापि बुद्धिविकासः भवति पङ्कच्छिदः फलम् एतत् इवन् इन् ऐ जस्ट् सा इन् द डिक्शनरी दिस् दट् इस् अ सीड् इट्स् समवेयर आई नोटेड डाउन स्ट्राइकनस पोटैटोरम समथिंग आई कांट इट्स अ सीड विच प्यूरिफाइज वाटर मे बी जस्ट एज अर्लियर वी यूज टू पुट दिस पोटैशियम परमांगनेट क्रिस्टल्स एवं दिस हैज दट पोटैश दट कंटेंट इन दोज सीड्स अतः तत् किं कुर्वन्ति पूर्वं कतक इत्यपि तस्य नाम आसीत् कतक बीजम् इति पङ्कच्छिदः फलं फल पङ्क पङ्क इत्युक्ते केसरु दट् पङ्कच्छिदः फल फलस्य निकषेण आविलम्पयः आविलम् इत्युक्ते दट् मडी वाटर् आविलम्पयः पङ्किलम्पयः निकषेण निकष इस् यूजुअली दट् दो सीड्स् आर् mixed and rubbed actually. Nikasha is gharshanam, maybe stirring the water with those seeds. And then what happens, all the impurities, they settle at the bottom. So that is how they clean water. Earlier they used to do that. So atra sahavadati yatha pankachidaha phalasya nikashena avilampayaha. इव तत्र उपमालङ्कारः एतस्य द्वितीयपादे यथा एवं भवति तथा अत्र पङ्कच्छिदः फलं महाराजः एषः आविलम्पयः इति तथा तस्य एतत् करोति उपमां उपमाद्वारा द्वयोः समानधर्मम् अत्र निरूपयति विदूषकं विलोक्य शृणुमो विवक्षितम् आर्यस्य शृणुमः शृणुमः विवक्षितम् किं वक्तुम् इच्छति आचार्य गौतमः किं वक्तुम् इच्छति अतः पृच्छामः तत्र का हानिः महाराजस्य महाराजेन सह सर्वदा भवति खलु अतः प्रायः तस्यापि वैदुष्यं स्यात् इति सः वदति गणदासः गणदासं विलोक्य पूर्वं किम् उक्तवती शृणुमो विवक्षितम् आर्यस्य इति वदति तदा विदुषकः किं करोति सः अतीव चतुरः साक्षिणीं तावत् पृच्छ क्रमभेदो लक्षितः तं भणिष्यामि सः वदति न अहं प्रथमं न वदामि प्रथमं साक्षिणीं पृच्छ साक्षिणी का परिव्राजिका साक्षिणी इत्युक्ते निर्णायिका प्रथमं सा वदतु अनन्तरं यतः यदि एषः किमपि वदति अनन्तरं सापि निर्णयं श्रावयति मालविका गच्छति अतः किञ्चित् समयम् एवमेव व्यर्थ वार्तालापेन एवं कुर्मः इति तस्य मनसि अस्ति अतः साक्षिणीं तावत् पृच्छ इत्युक्ते प्रथमं तां पृच्छ क्रमभेदः लक्षितः तं भणिष्यामि लक्षितः क्रमभेदः यत् अहम् उक्तं क्रमः न अनुसृतः इति अनन्तरं भणिष्यामि वदिष्यामि गणदासः इदानीं परिव्राजिकां पृच्छति भगवती तथा दृष्टम् अभिधीयतां दोषो वा गुणो वा तां पृच्छति पूज्ये
यथा दृष्टं भवती तु मालविकायाः मम शिष्यायाः नर्तनं गायनं सर्वं दृष्टवती एव अतः अभिधीयताम् अभिधीयताम् इत्युक्ते यथावत् यथार्थतो दोषः अस्ति वा गुणः अस्ति वा कथम् अस्ति इति कृपया वदतु। अत्र एतदपि अस्ति सामान्यतः निर्णायकाः द्वयोः नर्तनं दृष्ट्वा अनन्तरं वदन्ति। अत्र कालिदासस्य तु लक्ष्यं मालविकायाः नर्तनं नर्तनकौशलं तत्सर्वं तस्य परिचायनम् अतः नो चेत् एषा न तद् हरद तस्य शिष्यायाः नर्तनं भवतु अनन्तरं वदामि इति सा वक्तुम् अर्हति स्म किन्तु तथा न वदति। यथाशास्त्रं सर्वम् अनवद्यम् अदोषपूर्णम् इत्युक्ते तत्र किञ्चिदपि अनवद्यम् इत्युक्ते निर्दोषपूर्णम् अतीव परिपूर्णम् आसीत् इति। इदानीं परिव्राजिकायाः अत्र अस्मिन् द्वितीय अङ्के ये यानि पद्यानि सन्ति तत् प्रायः नाट्यं ये नाट्यशास्त्रं ये अभ्यसितुम् इच्छन्ति अथवा या कापि कला भवतु केवलम् अत्र यद्यपि नाट्यशास्त्रम् उद्दिश्य एतानि पद्यानि कालिदासेन उक्तानि तत् जीवनकला एव तत्र सत्त्वस्था भव इति। यत्किमपि कार्यं कुर्मः वयं पाककार्यं कुर्मः तत्रापि तादात्म्यं तल्लीनता दट् सिंगल माइंडेड कॉन्सेंट्रेशन एव्रीवेर इट इज रिक्वायर्ड इट्स वेरी वेरी एसेंशियल। कार्यालये कार्यं कुर्मः यत्र कुत्रापि भवतु सत्वस्था इज बी टू अवर सेल्फ वी विल नॉट गिव अप अवर इंडिविजुअलिटी दट इज द मीनिंग वाई even to this day why Kalidasa is regarded as Kavikula Guru is because the words that he uses they carry such weightage and I don't think anybody else it's Kalidasa shaili yatha saha vadati satvastha bhava iti pratyekasya eka bhinna shaili aham anya kapi asti tatha gayami chet anukaranam bhavati स्वयं मम एव इंडिविजुअली ऑल ऑफ अस डेवलप वन दट इंडिविजुअलिटी दट इज द ब्यूटी इजंट इट दट्स द आर्ट ऑफ लिविंग तत्सर्वं वयम् अत्र बहुधा द्रष्टुं शक्नुमः। अतः अत्र परिव्राजिका एवमेव सामान्यतया अत्युत्तमं तथा न वदति। पश्यतु तस्याः वाक्यमेव शृणुमः यथा शास्त्रम् इत्युक्ते नाट्यशास्त्रानुगुणं सर्वं अनवद्यम् परिव्राजिकायाः वाक्येषु कालिदासस्य नाट्यवेदे कियत् ज्ञानम् आसीत् इति बहु सम्यक् ज्ञायते। एतदपि अत्यन्त अत्युत्तमं पद्यं यतः तत्र अङ्कद्वयेपि विषयः स एव नाट्यस्पर्धा कथम् आसीत् शिक्षकः कथम् अस्ति लयः किं मध्यगतिः सर्वम् अत्र भवति। अङ्गैरन्तर्निहितवचनैः सूचितः सम्यगर्थः पादन्यासो लयमनुगतस्तन्मयत्वं रसेषु शाखायोनिर्मृदुरभिनयस्तद्विकल्पानुवृत्तौ भावो भावं नुदति विषयात् रागबन्धस्य एव। अत्यन्त प्रमुखः अंशः भावो भावं नुदति अङ्गैरन्तर्निहितवचनैः सूचितः सम्यगर्थः पादन्यासो लयमनुगतस्तन्मयत्वं रसेषु शाखायोनिर्मृदुरभिनयस्तद्विकल्पानुवृत्तौ भावो भावं नुदति विषयात् रागबन्धस्य एव। अन्वयं पश्य एकवारम् एतत् अङ्गैः अन्तर्निहितवचनैः सूचितः सम्यक् अर्थः पादन्यासः लयमनुगतः तन्मयत्वं रसेषु शाखायोनिः मृदुरभिनयः तद्विकल्पानुवृत्तौ भावः भावं नुदति विषयात्
रागबन्धः स एव अन्तर्निहितवचनैः प्रथमपदम् अन्तर्निहितवचनैः अङ्गैः अर्थः सम्यक् सूचितः अन्तर्निहितवचनैः अङ्गैः अर्थः सम्यक् सूचितः द्वितीयपादे पादन्यासः पादन्यासो सन्धिः तत्र विसर्ग विसर्गस्य उत्वम् पादन्यासो लयम् अनुगतः रसेषु तन्मयत्वम् पादन्यासः लयम् अनुगतः रसेषु तन्मयत्वम् शाखायोनिः अभिनयः शाखायोनिः अभिनयः मृदुः तद् विकल्पानुवृत्तौ शाखायोनिः अभिनयः मृदुः तद् विकल्पानुवृत्तौ भावः भावं नुदति भावः भावं विषयात् नुदति रागबन्धः स एव भावः भावं विषयाद् नुदति विषयाद् अत्र भावः विषयाद् भावं नुदति अपि भवति रागबन्धः सः एव अत्यन्तनाट्यवेदस्य प्रायः सारसर्वत्रम् अत्र उक्तम् इति एकैकं तस्याः अतीव सूक्ष्म दर्शिता इत्युक्ते सा केवलं इन् अ नट्शेल् सर्वसमतात्पर्यरूपेण न वदति तस्याः मालविकायाः नर्तनस्य प्रत्येक अंशं किमर्थं तद् अतीव उत्तमम् आसीत् इति वदति अन्तर्निहितवचनैः अङ्गैः अर्थः सम्यक् सूचितः प्रथमं किं वदति आङ्गिकाभिनयः भवति वाचिकाभिनयः भवति तद् एतद् आहार्यं तु अधिक अत्यधिक अतीव अल्पमेव अधिक आभरणानि तथा नासीत् तथापि तत्र औचित्यम् अस्ति वेषभूषणे अपि अग्रिमं चतुर्थं किं सात्विकाभिनयः स एव सर्वान् भावान् अतिशेते यद्यपि सामान्यकथावस्तु अथवा गायनवस्तु भवति यथा नर्तकः नर्तकी वा अभिनयं करोति तेन एव तस्य गीतस्य अभिनयस्य एकः उत्तमश्रेष्ठस्तरः भवति अतः प्रथमपादे किं भवति तस्याः अन्तर्निहितवचनैः यत् साहित्यम् आसीत् शर्मिष्ठायाः गीतम् आसीत् तत् एकैकपदस्यापि अर्थः अङ्गैः सम्यक् सूचितः अत्यन्तसूक्तरूपेण तद् तत्र यत् दर्शनीयम् आसीत् अङ्गाङ्गद्वारा तत् सर्वम् अतीव समीचीनतया सा सूचितवती अनन्तरं पादन्यासविषये पादानां तद् लयस्य लयमनुगतं कदाचित् एतत् सर्वं इदानीं सङ्गीतस्य यस्य रागानां विषये अधिकज्ञानं न भवति केवलं साहित्यं केचन आस्वादयन्ति केचन रागस्य वादि संवादि स्वराणां विषये आलापनं यथा भवति कियत् दीर्घं षड्जे एव सः एवम् अर्धघण्टाम् एवं गीतवान् कथं तद् गान्धार पञ्चम एकैकस्वरे अपि सः कथं स्थित्वा स्थित्वा एवं गीतवान् इति प्रत्येकं वेरि वेरि द क्रिटिक्स् म्यूसिक् क्रिटिक्स् आर् आर्ट् आर्ट् क्रिटिक्स् दे आर् वेरि वेरि connoisseurs of art and they know how to comment about this. They don't just tell it was a very good, wonderful, nothing like that. Elaborately they do that, comment on that. Evameva esha vadati. Padanyasah khatam asit. Padanyasah tasyah yatha padasya yatha
तत्र इट इज नॉट स्टैम्पिंग द ग्राउंड तस्य कथम सा तत्र रंगमंचे नर्तनं कृतवती लयम अनुगतः यत् यथा तत्र लयः आसीत् तद् तदनुगुणमेव सा नर्तनं कृतवती रसेषु तन्मयत्वं यत्र यत्र यः रसः अपेक्षितः तन्मयत्वं तत्रैव तल्लीना भूत्वा सा तत् कृतवती शाखायोनि दिस इज आल्सो अ टेक्निकल टर्म डिफरेंट हस्तास दिस आर ऑल हाउ दे होल्ड देयर हैंड डिफरेंट मुद्रास एंड व्हेन दे होल्ड देयर हैंड हाउ द बॉडी हाउ मच इट शुड विच एंगल इट शुड बी वेरी वेरी टेक्निकली दिस अहम तो नर्तनम न जानामि नर्तने विषये मम ज्ञानम अतीव अल्पमेव अतः एते सर्वे पारिभाषिक पदानि नृत्य नाट्यशास्त्रे अतः ये एतद् ज्ञातुम् इच्छन्ति अथवा प्रायः ज्ञातवन्तः अपि श्रोतृषु यदा आचार्य द्वारा एतत् सर्वं तैः उच्यते एवं शाखायोनिः इत्युक्ते तद् अन्य अर्थमपि वक्तुं शक्यते देह देहमेव एकः वृक्षः इव भावयित्वा तस्य वेरी सटल मूवमेंट्स एंड ऑल दैट इज एनएक्टेड विकल्पानुवृत्तिः इत्युक्ते संचारी भावः भावः एकः तु रसः प्रधानतया भवति संचारी भावः प्रसंगानुगुणं व्यभिचारी भावः इत्यपि भवति तद् तत्सर्वम् अत्यंत इदानीं प्रथम वाक्य पदे निर्वेदं द्वितीय पदे आशां तृतीय पदे किमपि संकल्पं चतुर्थ पदे आत्मार्पणं एवं भिन्न भिन्न रसं रसान् सा भावः विषयात् भावं नुदति नुदति इत्युक्ते प्रेरयति देयर इज सो मच ऑफ कंटिन्युटी अविच्छिन्न धारा प्रेक्षकाणां मनः एक क्षणमपि इतस्ततः न गच्छति तस्याम् एव नेत्रं तत्रैव कीलितः इव आसीत् रागबन्धः स एव गानं तु रागबन्धः इत्युक्ते तत्र दट म्यूजिकल कंटिन्युटी आल्सो दट वाज देयर सो एकैकं विषयमपि स्वीकृत्य सा अत्र वदति यदि एतद् अधिकम् अधिकं किञ्चित् यदस्ति तद् अग्रे वदामि अस्तु किञ्चित् पश्यामः प्रश्नाः प्रायः अत्र न सन्ति इति मन्ये प्रियङ्गुवृक्षः इति तस्य श्यामा इति अन्यनाम अस्ति इट्स् अ सम से इट इज दिस पेपर क्रीपर but some in some this things it is said as it's a tree or a shrub atah don't worry about that it's if you want to take it as a creeper usually tatrapi kalidasa kavyeshu priyanga vrikshasya etat prasakti bhavati there are so many herbs and shrubs trees that names we do not know atah भवति हे भवति भवति इति पदमस्ति खलु तस्य संबोधनं भवति इति इति भवति तावदेव अस्तु समयः समाप्तः समापयामः अस्मिन् अंके तु एकैकस्य पद्यस्य अर्थस्य एव स्वारस्यं तत्र बहवः अंशाः एकस्मिन् पद्ये निहिताः अतः किञ्चित् एतस्य सूक्ष्मावगमनम् अतीव आवश्यकम् यतः अग्रे एवं न भवति अत्र अतः यत्र केवलं वर्णनम् इति न चिन्तयन्तु सूक्ष्मदृष्टिः कालिदासस्यापि तस्य लयविषये लयसौष्ठवः स्वरविषये अंगांग चलन विषय सर्वं सह कथं सूक्ष्मदर्शी रससिद्धः कालिदासः
तद् वयम् आस्वादयामः अस्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 ही धन्यवादाः शुभ शुभरात्रि सोमवासरे पुनर्मिलामः।